हरिः ओम्। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुः भूतादिनिरव्ययः सम्भवो भावनो भर्ता प्रभुः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टा सविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतश्रिककुद्धामा पवित्रम् मङ्गलम् परम् ईशानः प्राणः प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणम् शर्मा विश्वरेताः प्रजाभवः अह संवत्सरो व्याळः प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः सर्वसुमनः सत्य समात्मा संहितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बशिरा बभ्रो विश्वयोनि शुचिस्रवाः अमृत शाश्वतस्थाणु वरारोहो महातपाः सर्वग सर्वविद्वानो विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंश्चतुर्भुजः ब्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांसु अमोघ शुचिरोर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशो श्रीमान् महीयात्मा महादृधृत् महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभ सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनशास्ता विसृतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रनीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा समृत सम्प्रमर्दनः अह संवर्तको वह्नि अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वविश्वविभुः सत्कर्ता सत्कृतः साधुः जगन्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्ट कृचिः सिद्धार्थ सिद्ध संकल्प सिद्धिधः सिद्धिसाधनः वृषा हि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभजो दद्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिपिविष्ट प्रकाशनः ओजस्तेजो दुतिधरः प्रकाशात्मा प्रतापनः रुद्रः स्पष्टाक्षरो मन्त्र चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः शिशुबिन्दु सुरेश्वरः औषधम् जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगाधिकृत् युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रजित् अनन्तजित् विश्वो विशिष्ट शिष्टेष्ट सेकण्डेनशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रदितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्द स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवो पुरन्दरः अशोकः सारस्तारः सौरः सौरिजनेश्वरः अनुकूलशशावर्त पद्मी पद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भशरीरभृत् महद्विरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः
अतुल शरभो भीमः समयज्ञो हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानमितासनः उद्भव शोभनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परद्धि परमस्पष्ट तुष्ट पुष्ट सुभीक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुषः प्राणः प्राणः प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः रुद्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थानो प्रमाणम् वीर्यमवीर्यम् अद्धो महाकोशो महाभोगो महादनः अनिर्विण्णः सविश्रो भूः धर्मयूपो महामकः नक्षत्र नेमि नक्षत्री क्षमः क्षाम समीहनः यज्ञ युजो महेज्यस्य कृत्सत्रम् सताङ्गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृता सुमुखः सूक्ष्मः सुघोष सुदस्रुत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वपसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वच्ची रत्नगर्भोदनेश्वरः धर्मकृद्धर्मी सदक्षरमनन्तक्षरम् अभिज्ञाता सहस्रांशो विधाता कृतरक्षणः गवस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरहोतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतवः सोमः पुरुषित्पुरुषोत्तमः विनियोजय सत्यसन्धो दासार्ह शाश्वतां पतिः जीवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिसन्तकः अजो महारः स्वाभाव्यो जितामित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपुरश्रीदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदास्वाङ्गो जितकृष्णो दृढसङ्कर्षणोचितः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् मगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा कण्ड परशु दारुणो द्रविणप्रदः द्विविस्पृक्पर्वदृग्व्यासो वाचस्पतिरयोनिजः साम निर्वाणम् भेषजम्भिषक् संन्यासकृत्यमस्सान्तो निष्ठा शान्तिपरायणः शुभाङ्गशान्तिस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्त क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपते श्रीमताम्बरः श्रीधर श्रीशः श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वच्छस्वङ्गशतानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिस्य न संशयः उदीर्न सर्वतश्चक्षुः अनीश शाश्वतस्थिरः भूषयो भूषणो भूति विशोक शोकनाशनः अच्छिष्मानच्युत कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मित्रविक्रमः कालनेमिनिः सौरी सोरदिनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशः हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देशक विष्णुः वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म ब्रह्मवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवसेद्धकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सोरसेनो यजुश्रेष्ठ सन्निवास सुयामनः भूता वासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शताननः एकोनैकसहातः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः
सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदी वीरः विषमशून्यो घृतासीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजोधन्यः सत्यमेधाधराधरः तेजो वृषोदितधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहो चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्बाह चतुर्वेद विवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंग स्तुतन्तु सन्तु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुन्दो रत्ननाभ सुलोचनः अर्गो वाजसनशृङ्गी जनित सर्वविद्यैः सुवर्णबिन्दु रक्षोभ्य सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतोपो सर्वज्ञ सर्वतोमुखः सर्वसुव्रत शुद्धः शत्रुजि चतुर्तापनः निग्रोधो दुम्बरो स्वतः चाणूरान्ध्रनिषूदनः सहस्राची सप्तजिह्वा सप्तैजा सप्तवाहनः अमूर्तिरनुगोचिन्त्यो भयकृद्भयनाशनः अनुबृहत्कृतस्थूलो गुणभ्रो निर्गुणो महान् अद्रुत स्वदृत स्वास्थ्य प्राग्वंशो वंशवर्धनः भारभृत्कलितो योगी योगी स सर्वकामदः आश्रम श्रमणः क्षामः सुपन्नो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विक सत्य सत्य धर्मपरायणः अभिप्रायः प्रियार्हो न प्रियकृत् प्रीतिवर्धनः विहाय सगते ज्योतिः सुरुचिर्हृतबुद्विभुः सविर्विलोचन सूर्यः सविता रविलोचनः अनन्तः सुभोक्ता सुखदो नैकदोऽग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनातनतमः कपिलः कपिलव्ययः स्वस्तिदा स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्र कुण्डली चक्री विक्रम योजित शासनः शब्दाधिक शब्दसः शिशिरसवरीकरः अक्रूर पेसलो दक्षो दक्षिण क्षमिणामरः विद्वत्तमो वेतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्याः पुण्यो दुःस्वप्ननाशनः वीरः रक्षण सन्तो जीवनं पर्यवसितः अनन्तरूपो ननन्तश्रीः शतमन्युर्भयापः चतुरस्रो गभीरात्मा विजितो व्याविशोदिशः अनादिर्भोद्भवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मानि भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहास प्रजागरः ओद्वक सदाचारः प्राणदः पर्णः प्रमाणम् प्राणनिलयः प्राणदुत् प्राणजीवनः तत्त्वम् तत्त्वविवेकात्मा जन्म मृत्युजराधिकः भूर्भुवः स्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञभुज्ञम् अन्नमन्नादेव च आत्मयोनि स्वयंजातो वैकानसामगायिनः देवकी नन्दन स्रष्टा क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री सङ्गधन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ओम् नम इति शङ्खबृन्नन्दकी चक्री सङ्गधन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ओम् नम इति वनमाली गदी सङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी सङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु।